हरे राम हरे राम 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 हरे हरे, हरे कृष्ण हरे कृष्ण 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 हरे हरे। श्री सद्गुरुवाचे इंद्रद्युम्न यदि ख्यातो राजासीत् पांड्यमंडले अगस्त्यस्य निदेशेन विष्णुव्रतपरो भवत् कदाचित् आगजौ द्रष्टुम् राजानम् कुम्भसंधवका न चक्रे सत्क्रियाम् तस्य विष्णुम् दम्भेन पूजयन् विसृज्य यो गुरुम् साक्षात् आगतम् दैवतम् परम् पूजयति अन्यदैवम् च भाग्यहीनः स एव सः शिक्षार्थम् निजशिष्यस्य गुरुः शापम् ददौ तदा यागित्वम् कौञ्चरीम् योनिम् मदोन्मत्तः स्वभावतः किञ्चिदालोच्य भगवान् कृपालुः कुम्भसंधवकः स्वयमेव जगादैव शापमोक्षम् च भूपतेः यदा सर्वेश्वरो विष्णुः हस्तग्राहेण भूपते उद्दृश्यति शापात्त्वम् तदा मुक्तो भविष्यसि। एवम् शप्तो महाराजो गजो भूत्वा महामने सञ्चचार मदोन्मत्तः करेणु गणसंयुतः स कदाचित् धर्मकाले जलाशयमुपागतः जलक्रीडाम् समारेभे करेणु कलभिः सह तस्मिन्ने जलाशये कश्चित् ग्राहो जग्राह तत्पदम् यदृच्छया शुचम् प्राप बलिना पीडितो बलिम् त्यक्त्वा करेण महा सर्वाः कलभाश्चे गजास्तदा वनम् यजुः स्वयम् भीतः मृत्युग्रस्तम् यथा जनाः अनाथम् स्वम् विलोक्याथ गजेन्द्रो दुःखितो वृषम् चकर्ष मकरग्रस्तम् आत्मानम् नशसा गतः संवत्सर सहस्रे तु गतेप्येवम् गजाधिपः आजुगाव जगन्नाथम् पूर्वजन्म स्मृतिर्वशात् गजेन्द्र उवाच नमो भगवते तस्मै सृष्टिस्थित्यन्तकारिणे मूलकारणभूताय जगताम् ईश्वराय ते सर्वप्रमाणमूलाय प्रमाणातीतरूपिणे साक्षिणे स्वप्रमाणाय सत्यरूपाय ते नमः। ज्ञातृज्ञानज्ञेयभूतत्रिपुटीरूपसाक्षिणे विविक्ताय विशुद्धाय वेदवेद्याय ते नमः। नमो वेदान्तवेद्याय वेदान्तस्यापि साक्षिणे एवम् वेदान्तदूराय वेदान्ताय च ते नमः। नमः स्वयम् प्रकाशाय सर्वलोकप्रकाशिनि न केनापि प्रकाश्याय प्रकाशाय नमो नमः। नमो नमो निर्गुणाय सगुणाय नमो नमः। मायागुणविहीनाय गुणातीताय ते नमः। यद्भावेन जगद्भावो यदभावेन शून्यता नमामि जगदाधारम् परम् कारणकारणम् अशून्यम् शून्यवज्ञातम् शून्यतायाश्च साक्षिणम् तमसः परमम् तत्त्वम् नमामि पुरुषोत्तमम् अचिद्रूपम् च चिद्रूपम् चिवचिद्रूपमीश्वरम् वन्दे चिदचिदातीतरूपम् चिद्रूपम् अव्ययम् असद्रूपम् च सद्रूपम् सदसद्रूपमीश्वरम् वन्दे सदसदातीतरूपम् सद्रूपमव्ययम्। श्रीसद्गुरुरुवाचि निर्विशेषपरम् ब्रह्मपरम् स्तोत्रमिदम् सुराः श्रुत्वापि नागजुस्तत्रे नाहम् नाहमितीतरे एवम् गजेन्द्रम् अवितुम् त्वरया मुकुन्द स्त्वष्टा मुकुन्दस्तु अष्टायुधानि परिगृह्य भुजाष्टकेने आरुह्य चापि गरुडम् सगपार्षदैश्च देवासुरैः मुनिगणोरगकिन्नरैश्च आविर्बभूव सगसा निज नीलकान्त्या विस्वापयन् त्रिभुवनम् कनकाम्बरश्च श्रीवत्स कौस्तुभधरः क्षितपारिजातो मन्दस्मितार्द्रवदनो मधुसूदनोऽयम् चक्रेड नक्रवदनम् विनिपाट्य पश्चात् जग्राह तद्विरद पुष्करमादरेण सारूप्यमाप पुरुषोत्तम पाणिपद्मस्पर्शेन मुक्त भवबन्धन शृङ्खलोऽभूत्। कृत्वापराधमथ देवलशापमाप हूहू पुरा मकरवत् पदपीडनेन अदीव केशवकराब्ज विशिष्ट चक्रस्पर्शेन सत्रिदिवमाप विमुक्त शापः स्थूलम् दपुश्च गजरूपमथो विधाय शैलम् च विष्णुपदमाप परम् गजेन्द्रः नाम्नापि हस्तिगिरिदेश इति प्रसिद्धिम् सम्प्राप सर्वमुनिसिद्धसुराश्रिताङ्घ्रिः। पश्येदष्टभुजम् विष्णुम् गजेन्द्र सरसस्तटे संसार बंधनाशाय मोक्षकामो नरोत्तमः।